कदाचित् चत्वारः चत्वारि पदानि किल समासे चत्वारि पदानि भवन्ति चेत् चत्वारि पदानि तर्हि पञ्च पञ्च किल तर्हि सत्यं तर्हि पञ्चपदानि भवन्ति चेत् तत्र सन्देहः आसीत् ह्यः सन्देहः आसीत् नाम कथं तत् कथं कर्तव्यमिति केऽपि जानन्ति मल्टिप्लिकेशन् कर्तव्यं किल तदेव मल्टिप्लिकेशन् कर्तव्यमेव तत्र किमपि इक्वेशन् उक्तवान् इक्वेशन् दर्शितवान् खलु इक्वेशन् दर्शितवान् खलु अहं यूट्यूब् मध्ये विकिपीडिया मध्ये अनन्तरं मयापि अत्र दर्शितं खलु तत्र इक्वेशन् नास्ति वा विकिपीडिया मध्ये दर्शितम् अन्यत् भावयामि तदपि दृष्टम् अस्माभिः एकं निमिषं स्क्रीन् शेर् करोमि अधुना द्रष्टुं शक्नुवन्ति भवन्तः शक्यते शक्यते अत्र इदमेव इक्वेशन् खलु सत्यम् अत्र n इति वर्तते खलु n इत्यस्य स्थाने कति पदानि वर्तन्ते इति भवन्तः लिखन्तु अधुना पञ्चपदानि वर्तन्ते चेत् C5 इक्वल् टु 2 into 5 2 into 5 नाम 10 भवति 10 फैक्टोरियल फैक्टोरियल इत्युक्ते एवं क्रियते अस्माभिः 10 into 9 into 8 into 7 into 6 into नाम एकं नाम 1 पर्यन्तम् अस्माभिः एवं लिख्यते 10 into 9 into 8 into 7 into 6 into एवं up to 1 we have to write एवं अत्र n plus 1 इत्युक्ते n value 5 अस्ति 5 plus 1 6 खलु 6 फैक्टोरियल इत्युक्ते 6 into 5 into 4 into 3 into 2 into 1 अनन्तरं n इत्युक्ते पुनः 5 into 4 into 3 into 2 into 1 अधुना तत्र इतस्ततः तत् क्रियते चेत् आहत्य पञ्चपदानि भवन्ति चेत् कति आगच्छति इत्युक्ते 42 पॉसिबिलिटीस् आगच्छन्ति एवम् आचार्यः नावगत एकवारमपि वदति किम् तत्र n भवति खलु n इत्यस्य स्थाने कति पदानि वर्तन्ते इति अत्र लेखनीयम् सत्यम् अधुना पञ्चपदानि इत्युक्ते पञ्च अत्र n इत्यस्य स्थाने पञ्च लेखनीयं सो 2 into 5 10 भवति 10 फैक्टोरियल एतस्य फैक्टोरियल इति अर्थः फैक्टोरियल इत्यस्य कः अर्थः इत्युक्ते 10 into 9 into 8 into 7 into 6 into 5 into 4 into 3 into 2 into 1 एवं लेखनीयम् अनन्तरं अधः 5 plus 1 6 भवति 6 फैक्टोरियल लिखन्तु अनन्तरं n इत्युक्ते n 5 अस्ति खलु 5 फैक्टोरियल तर्हि तत्र डिविजन् तत्सर्वं क्रियते चेत् अन्ततो गत्वा 42 आन्सर् आगच्छति एतत् भवन्तः कुर्वन्तु भवताम् अवगमः भवति चेत् सम्यक् भवति एवम् अधुना नाम पद चतुष्टयं तत्र नावगतः इति कृत्वा दर्श्यते चेत् समीचीनं भवति नावगतः विषयः अत्र बोर्ड अस्ति मम गृहे तत्र दर्शयामि चेत् भवन्तः अवगच्छन्ति वा न वा इति तत् शब्दः न श्रूयते भवतां तत्र एतत् मम पृष्ठे एकं बोर्ड अस्ति खलु वैट् बोर्ड तत् द्रष्टुं शक्नुवन्ति वा भवन्तः दृश्यते दृश्यते किमस्ति तत्र किम् अक्षराणि न दृश्यन्ते अक्षराणि न दृश्यन्ते बोर्ड एव दृश्यते अक्षराणि न दृश्यन्ते अक्षराणि न दृश्यन्ते वा तत्तु अस्मिन् एल्लार्ति कर्तुं न शक्यते किम् आचार्यः इदानीं एवं पदद्वयम् इति चिन्तयतु एवं तर्हि सी एन् इत्युक्ते C into 2 C into 2 C what is C C इत्युक्ते नंबर अस्ति कैटलन नंबर C doesn't matter actually n इत्यस्य स्थाने भवन्तः एवं स्वीकुर्वन्तु तत्र एकं निमेषं 2 into 2 factorial एकं निमेषं तिष्ठन्तु क्षणं तिष्ठन्तु अत्र लिखिते मया पश्यन्तु तदेव फार्मुला अस्ति खलु इदं CN इति ओके CN तत्र n अधः वर्तते
तदेव लिख्यते तत्र 5 components are there. Okay, 5 components are there. द्रष्टुं शक्नुवन्ति वा न वा? शक्यते। आम् 5 components are there, so 2 into 5 5 into 1 into 2 okay factorial by divided by इति तस्य अर्थः एवम् एवम् अत्र किमस्ति n5 अस्ति खलु 5 + 1 5 + 1 factorial into 5 factorial अस्य कः अर्थः 2 into 5 इत्युक्ते किं भवति 10 भवति एवं 10 अत्र 5 + 1 6 एवं खलु अस्य कः अर्थः इत्युक्ते 9 into 8 into एकं निमेषं 10 into 9 into 8 into 7 into 6 into 5 into 4 into 3 into 2 into 1 एवं 1 2 3 4 5 6 7 8 9 10 एवं तर्हि 6 इत्यस्य एवमेव लिखन्तु भवन्तः एवम् एतत् ब्राकेट् मध्ये स्थापयन्तु 5 इत्यस्य एवं एवं खलु ज्ञातं वा न वा अधुना ज्ञातं सत्यं ज्ञातं अधुना एतत् इदं गच्छति खलु गच्छति तर्हि अधुना 6 अनन्तरं 6 एतद् उभयमपि गच्छति सत्यं डिलीट् करोमि अहम् एवम् अनन्तरं 7 तदेव तिष्ठति अत्र लिखन् 9/3 अत्र पश्यामि 5 2 अनन्तरम् अत्र 1 गच्छति 9 3 तदेव भवति सत्यं एवं 3 1 भवति अनन्तरं 4 भवति 2 1 4 एवं अधुना कौण्ट् कुर्वन्तु 2 into 3 न इदानीं 4/4 अस्ति खलु 4/4 नास्ति वस्तुतस्तु अत्र एकनिमिषं किं कृतं मया 3 3 अस्ति खलु अत्र अस्तु 4 2s इति लिखामि अत्र ओके 1 भवति अनन्तरम् अत्र 1 भवति एवं अत्र 2 तदेव भवति 2 भवति तर्हि 1 अधुना चिन्तयन्तु 2 into 3 6 6 2s 12 12 7s 12 7s 12 7s 84 खलु 84 by 2 equal to 42 आगतं वा आम् अधुना 6 इति स्वीकुर्वन्ति अत्र अस्य स्थाने 6 इति तर्हि सर्वमपि परिवर्तते अवगतं वा अवगम्यते एतस्य फार्मुला यद् वर्तते तत् एवम् अतः 5 इत्युक्ते 6 पासिबिलिटीस् 6 पदानि वर्तन्ते चेत् 7 पासिबिलिटीस् इति वक्तुं न शक्यते द नम्बर् विल् इन्क्रीस् एवम् अस्तु
अधुना एतत् पश्यामः संस्कृत कंपाउंड जनरेशन विथ अ फोकस ऑन द ऑर्डर ऑफ ऑपरेशंस इति मम शोधकार्यं वर्तते एवं तत्र what I did was I have tried to generate the Sanskrit compounds automatically from a given paraphrase, that too analytical paraphrase. नाम विग्रहवाक्यात् नाम तदपि अलौकिक विग्रहवाक्यात् समस्त पदं यावत् अस्माभिः कथं यन्त्रमाध्यमेन कर्तुं शक्यते इत्यस्मिन् विषये मम शोधप्रबन्धः वर्तते। तस्मिन् विषये किञ्चित् वदामि, अनन्तरं तत् टूल् अपि दर्शयामि। एतत् प्राक् दर्शितं मया, अधुना एकवारं पुनः पश्यामः तत्र कथं मया एतत् कृतम् इति। फर्स्ट I would like to discuss the compound process and what are the various theoretical issues in compound formation and how I have classified the sutras and what is what else the information is required. I mean, some information is required to implement these sutras. What is that information apart from the words? So that we have discussed in this particular thing, and finally I will conclude that thing. So first, the question may rise that Panini, okay, he has written the sutras related to compounds, right? Almost 400 sutras are there in Ashtadhyayi. Those deal with the formation of the compounds, right? So have you seen any prakriya in that particular compounds? Has any prakriya? Prakriya tatra bhagavat bhi Panini Mahodaya tatra prakriya evam rupena bhavati ado evam kuru तदनन्तरं एतत् करोतु इति किमपि उक्ता कापि प्रक्रिया उक्ता वा? पाणिनेन न उक्ता। एवं खलु? परन्तु पाणिनेः मनसि निधाय एव सूत्राणि विरचितानि। सत्यं तत् सत्यं। सर् मनसि निधाय सूत्राणि उक्तानि तत् ज्ञायते, किन्तु प्रक्रिया एतदनन्तरम् इदमेव करोतु इति स्पष्टप्रतिपत्त्यर्थं किमपि तत्र लिखितं वा तैः? आनुपूर्वी किल प्रक्रियायाः आनुपूर्वी प्रक्रियायाः आनुपूर्वी आदौ एतत् करोतु, आदौ ए इति कार्यं करोतु, तदनन्तरं बी इति करोतु, तदनन्तरं सी करोतु, तदनन्तरं डी करोतु इति उक्तं वा? नोक्तं। तथापि सूत्राणां प्रवृत्तौ प्रकाराः उक्ताः खलु? प्रकाराः उक्ताः सः अन्यः विशेषः, किन्तु तत्र क्लेशः कुत्र भवति इति अहं दर्शयामि, तदा भवतां स्पष्टप्रतिपत्तिः भवति। एवं तत्र पश्यन्तु, नाम स्पष्टरूपेण एवं प्रक्रिया एवमेव कर्तव्या इति कुत्रापि नोल्लिखिता। एवं अत्र तथापि समाससंज्ञा प्रथमं विधीयते किल? समाससंज्ञा प्रथमं विधीयते आचार्याः। तत्र समाससंज्ञायाः आदौ प्रवृत्तिः भवति, तदनन्तरं किं भवति तत् सर्वं वदामि। कुत्र स्पष्टप्रतिपत्तिः कुत्र नास्ति, तत्र क्लेशाः के इति एकवारं वदामि अहम्। अस्तु अस्तु। सो आदौ समास प्रक्रिया कुतः आरभ्यते इत्युक्ते विग्रहवाक्यात्। अत्र पश्यन्तु, मया तावत् लौकिक विग्रह नाम समास प्रक्रिया कुतः आरभ्यते? अलौकिक विग्रहवाक्यात् एव खलु? सत्यं तदेव राज महाराजः इति मया साधनीयमस्ति। एवं लौकिकः इत्युक्ते लौकिकशब्दस्य कः अर्थः? लोके प्रयुज्यमानः लौकिकः, लोके उपयुज्यमानः, एवं खलु लौकिकः इत्युक्ते। अलौकिक इत्युक्ते लोके तस्य उपयोगः न क्रियते अस्माभिः, शास्त्रनिर्वहणार्थमेव तत्र अस्माभिः उपयुज्यते। सो राजन्सु महत्सु इस् द एनालिटिकल paraphrase, अलौकिक विग्रहवाक्य, and after that I am adding samasanta pratyaya by the rule raja sakibhyash touch. So here touch is added to this particular thing, and after that एतत् यद् वर्तते राजन्सु मात्सु टच इति यद् वर्तते तस्य सम्पूर्णस्यापि भागस्य समाससंज्ञा अस्माभिः क्रियते by the rule प्राकडारात् समासः।
तदनन्तरं सम्पूर्णस्यापि प्रातिपदिकसंज्ञा विधीयते कृत्यतिसमासाश्च इत्यनेन सूत्रेण। तदनन्तरम् अधुना उपसर्जनसंज्ञा अस्माभिः विधीयते। कस्य उपसर्जनसंज्ञा भवति इति एतत् सर्वम् अस्माभिः द्रष्टव्यम्। सो द प्रथमानिर्दिष्टं समास उपसर्जनमिति। समासे यत् प्रथमानिर्दिष्टं पदं वर्तते, समासे इत्युक्ते समासविधायकशास्त्रे यत् प्रथमानिर्दिष्टं पदं वर्तते तस्य उपसर्जनसंज्ञा अस्माभिः वक्तव्या। सो हियर how to identify how to assign a label उपसर्जन, कथम् अस्माभिः उपसर्जनसंज्ञा देया इति प्रश्ने समासविधायकशास्त्रं किमस्ति इति आदौ द्रष्टव्यम्। अत्र पश्यन्तु, सन् महत् परमोत्तमोत्कृष्टाः पूज्यमानैः इति वर्तते। तर्हि सन् महत् परमोत्तमोत्कृष्टाः इति द्वन्द्वसमासः, इदं तावत् प्रथमान्ते वर्तते। अतः महत् सु इति प्रथमान्तं यद् वर्तते तस्य उपसर्जनसंज्ञा विधीयते। यतोहि तत्र महत् इति वर्तते, अतः अत्र महत् शब्दस्य पूर्वनिपातः नाम उपसर्जनसंज्ञा भवति। सो बै द रूल् प्रथमानिर्दिष्टं समास उपसर्जनम्। And what is the purpose of assigning a label? तत्र उपसर्जनसंज्ञायाः फलं किम् अस्ति इत्युक्ते तस्य पूर्वं प्रयोगः पूर्वनिपातः भवति। महत्सु राजन्सु अनन्तरं टच् पूर्वनिपातः। अत्र कार्यं मया एवं लिखितं बै उपसर्जनं पूर्वम् इति। तदनन्तरम् अलुक् इति कश्चन समासः भवति। अलुक् नाम सुब्लुक् न भवति चेत् अलुक् इति उच्यते। एतत् अनन्तरं पश्यामः। अनन्तरं सुब्लुक् विधीयते। सुपां लुक् भवति केन सूत्रेण इत्युक्ते सुपो धातु प्रातिपदिक इत्यनेन सूत्रेण। तर्हि महत् राजन् टच् इति भवति। तदनन्तरं पूर्वपदकार्यं भवति। टच् इत्यस्य टकारस्य लोपः भवति, एवं चकारस्य लोपे सति अकारमात्रम् अवशिष्यते। एवं महत् इत्यत्र तकारस्य स्थाने आकारः भवति। आन् महतः समानाधिकरणजातीययोः इत्यनेन सूत्रेण पूर्वपदकार्यं भवति। एवं कदाचित् पूर्वपदकार्यं किं भवति, उत्तरपदं निमित्तीकृत्य पूर्वपदस्य कार्यं भवति। एवं अतः प्रकृते उत्तरपदं निमित्तीकृत्य इति तत्र समानाधिकरणम् अस्ति इति मत्वा अस्माभिः एतत् सर्वं क्रियते। अनन्तरम् उत्तरपदकार्यम् इत्युक्ते कदाचित् पूर्वपदं निमित्तीकृत्य उत्तरपदस्य कार्यं भवति, कदाचित् समासान्तप्रत्ययं निमित्तीकृत्यापि उत्तरपदस्य कार्यं भवति। प्रकृते राजन् इत्यत्र यः अन् भागः अन् इति वर्तते तस्य लोपः भवति नस्तदिति इत्यनेन सूत्रेण। समासान्तप्रत्ययानां तद्धितसंज्ञापि वर्तते, अतः नस्तदिति इत्यनेन सूत्रेण तत्र लोपे महाराज आ। अनन्तरम् एतत् पदकार्यमपि एकं भवति, अत्र न अन्यत्र भवति, तद् अग्रे पश्यामः। अनन्तरं जेण्डर् नाम नाम समस्तपदस्य लिङ्गं किमस्ति चेत् उत्तरपदस्य लिङ्गं यद् भवति तदेव भवति। एवं द्वन्द्वेपि तदेव। बहुव्रीहौ तावत् अन्यपदाधारितं भवति। संख्या सामान्यतया अविभावसमासः एकत्वविशिष्टः भवति। अनन्तरं तत्पुरुषेपि एवमेव इतरेतरद्वन्द्वः द्विवचने भवति। कदाचित् तस्य अपवादाः अपि वर्तन्ते। समाहारद्वन्द्वः एकवचने भवति। बहुव्रीहौ तावत् विशेष्याधारितं भवति। संख्या विशेष्याधारिता भवति। अनन्तरं स्वराणां विषये अपि पूर्वपदप्रकृतिस्वरः अविभावो भवति। बहुव्रीहौ अपि एवमेव, द्वन्द्वेपि तत्पुरुष अन्तोदात्तस्वरः इति एवम्। अन्ततो गत्वा सुप्रत्ययः अस्माभिः योज्यते महाराज इत्यस्य, तर्हि अन्तिमं रूपं महाराजः इति भवति। एतावत् पर्यन्तं क्लेशः अस्ति चेत् वदन्तु एकवारं। डू यू हैव एनी डाउट्स रिगार्डिंग दिस प्रक्रिया? अस्ति वा? So if you don't have any doubts, then we will move. Okay, now see here, whatever I have mentioned na, I have written that particular thing, represented that particular thing in a flow chart. This is called flow chart. Okay, so here first alaukika vigraha vakya is there, and this alaukika vigraha vakya, if there is any samasanta pratyaya, you have to add alaukika vigraha vakya at the initial level only, and that entire thing will be designated as samasa sanya. अलौकिक विग्रह वाक्य दशायामेव समासान्त प्रत्ययाः यदि भवन्ति चेत् ते योजनीयाः। अनन्तरं सम्पूर्णस्यापि समाससंज्ञा भवति। अनन्तरं प्रातिपदिकसंज्ञा, अनन्तरम् उपसर्जनसंज्ञा, अनन्तरं पूर्वनिपातः, अनन्तरम् अलुक् अस्ति वा न वा इति द्रष्टव्यम्। यदि अलुक् अस्ति चेत् अलुक् मध्येपि विकल्पाः भवन्ति। यदि अलुक् मध्ये विकल्पाः भवति चेत् विकल्प नाम विकल्प इत्युक्ते either 0 or 1, एकवारं प्रवृत्ति एकवारं न
न प्रवर्तते। यदि प्रवर्तते तर्हि सुब्लुक् भवति, न प्रवर्तते तर्हि द्वितीयपदस्य सुब्लुक् भवति। सामान्यतया यदि विकल्पः न प्रवर्तते चेत् द्वितीयपदस्य लुक् भवति, तर्हि प्रथमपदे यः सुप् भवति तत् तथैव तिष्ठति। यदि विकल्पः प्रवर्तते चेत् कदाचित् प्रथमपदस्यापि लोपः भवति, नाम सुपः लोपः भवति। अनन्तरं यदि अलुक् नास्ति चेत् साक्षात् इतः पूर्णपातः अनन्तरं अलुक् नास्ति चेत् सुब्लुक्। प्रथमपदस्य लोपः इत्युक्ते प्रथमपदे विद्यमानः यः सुप्रत्ययः वर्तते तस्य लोपः भवति। अस्तु अस्तु अस्तु। अनन्तरं यदि अलुक् भवति, अलुक् नास्ति इति चिन्तयन्तु भवन्तः, तर्हि सुपं लुक् भवति द्वयोः पदयोः। अनन्तरं कदाचित् पूर्वपदकार्यं भवति चेत् तत् कर्तव्यं, पूर्वपदकार्यं नास्ति तर्हि उत्तरपदकार्यं द्रष्टव्यम्। एतद् उभयमपि नास्ति चेत् पदकार्यं द्रष्टव्यं। राजन् ङस् पुरुषासु इत्यत्र नकारस्य लोपः विधीयते खलु, तत् पूर्वपदकार्यं नास्ति, पदकार्यं भवति। अनन्तरं सन्धिकार्यं, यदि संधिः वर्तते चेत् तत् कर्तव्यम्। अनन्तरं लिङ्गस्य वचनस्य च निर्धारणं कृत्वा अन्ततो गत्वा विभक्तिकार्यम्। अल्टिमेट्ली वी हैव टू ऐड, फाइनली वी हैव टू ऐड द सुप्रत्यय टू गेट द form. Okay, this is one view actually. Another view is, first we have to assign the label samasa and then pratipadika sanya and then aluk. If there is aluk, then you have to do same thing, and after that subluk and all other things, and after that you have to assign the label upasarjana and purnipata and samasanta and uttarapada, purvapada karya and padakarya. This is another thing. So this particular thing is completely different from this thing, right? So which one is acceptable? That question may arise. So that's why I said that Panini has not explicitly mentioned the compound procedure. Now you understood why I said that particular statement? Yes, it's clear. What about others? If Yes, you have sir. any problem, you can ask me now. Yes, sir. Yes, sir. I understand. We understand. Understood, sir. So there is no such niyamaka. Niyamakam nasti. Ado upasajjana samanya kartavya va anantaram subluk kartavyam va. Ityatra niyamakam kimapi nasti. Evam khalu? Atra pashyantu upasajjana samanya कृता अनन्तरं पूर्णनिपातः अनन्तरं सुब्लुक् क्रियते। अत्र पश्यन्तु, आदौ सुब्लुक् क्रियते अनन्तरं उपसर्जनक संज्ञा क्रियते अनन्तरं पूर्णनिपातः। अत्र कः क्लेशः अस्ति इत्युक्ते तद् दर्शयामि। सुब्लुक् अनन्तरं उपसर्जन संज्ञा विषये तत्र क्रमविषये कः क्लेशः इत्युक्ते राजन्नस् अत्र पुरुष इति भवेत्, क्षम्यतां, पुरुषसु इत्यत्र षष्ठी इति विधायकसूत्रं वर्तते। अनन्तरं सुब्लुक् विहितः राजन्नस् पुरुषसु इत्यत्र। अनन्तरं प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सूत्रेण पुनः अत्र प्रत्ययाः सन्ति इति कृत्वा उपसर्जन संज्ञा विधीयते। So unnecessarily I have to invoke one sutra called pratyalope pratyalakshanam in this particular krama, whereas in this krama there is no need to add, no need to invoke the rule pratyalope pratyalakshanam. मध्ये तावत् प्रत्ययलोपे प्रत्ययलक्षणम् इति अत्र अस्मिन् क्रमे अवश्यम् आनेतव्यमस्ति। यतोहि उपसर्जन संज्ञायाः सुप् अस्ति वा न वा, प्रथमान्तम् इत्युक्ते यदि सुप् प्रत्ययस्य लोपः भवति चेत् प्रथमा विभक्तिः अस्ति वा उत कस्य विभक्तौ अस्ति इति कथं वा ज्ञातुं शक्यते। अतः प्रत्ययलोपे प्रत्ययलक्षणम् आवश्यकम् अस्मिन् पक्षे, अत्र तथा नास्ति। अत एव अस्माभिः अयं क्रमः स्वीकृतः। Unnecessarily we have to invoke one rule. Okay, अर्धमात्रा लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः। अतः तर्हि मध्ये तत् बृहत् सूत्रं वर्तते, तत् किमर्थम् अस्माभिः आनेतव्यम् इति कृत्वा तदेव अस्माभिः स्वीकृतम्। अनन्तरं समासान्तानां विषये अपि तत्र कश्चन विचारः वर्तते, तत् सर्वम् अधुना न वदामि। महाभाष्ये तावत् स्पष्टम् उक्तमस्ति, समासान्तप्रत्ययाः कुत्र योजनीयाः इत्युक्ते अलौकिकविग्रहवाक्यदशायामेव योजनीयाः। तत् सम्पूर्णस्य भागस्य समाससंज्ञा भवति इति तत्सर्वं
उल्लिखितं वर्तते तद् भवन्तः पश्यन्तु। शास्त्रविचारम् अत्र न वदामि। अत्र पश्यन्तु, how I have classified the sutras. So the main aim of this particular research work is to how far we can generate the compounds automatically from a given alaukika vigraha vakya. अलौकिक विग्रह वाक्यात् समस्त पदं यावत् कथम अस्माभिः यन्त्रमाध्यमेन कर्तुं शक्यते, कियत् पर्यन्तं वयं कर्तुं शक्नुमः, तत्र काः आपत्तयः वर्तन्ते, एतत् सर्वं द्रष्टुं मया अयं यत्नः कृतः. So this is the main goal of my research. For that, first I have to understand the sutras. So I have classified the sutras based on their operations. अधुना समास विधायकानि सूत्राणि यानि वर्तन्ते तेषां समेषां नाम सूत्राणाम् एका सूची, एका पट्टिका निर्मिता. एवमेव तत्र पूर्वपदकार्य विधायकानि सूत्राणि यावन्ति वर्तन्ते तेषाम् एका सूची, अलुक् विधायकानि सूत्राणि यानि वर्तन्ते तेषाम् एका सूची. अनन्तरं उत्तरपदकार्य सम्बद्धानि सूत्राणि यानि वर्तन्ते तेषाम्, एवं लिंग विधायकानि सूत्राणि तेषां, पूर्वपद विधायकानि सूत्राणि, उपसर्जन संज्ञा विधायकानि सूत्राणि, एतत् सर्वं मया तत्र कृतमस्ति. एकवारं दर्शयामि, तत् मम थीसिस् मध्ये भवन्तः द्रष्टुं शक्नुवन्ति. हा, अत्र पश्यन्तु, एवं दृश्यते सर्वैः? सर्वे द्रष्टुं शक्नुवन्ति? द्रष्टुं शक्यते, चिन्ता नास्ति. पश्यन्तु, समास विधायक कार्य, अत्र गणपाठे एतावन्ति सूत्राणि वर्तन्ते. नाम एतेषां सूत्राणाम् अनुप्रयोगार्थं, if I want to implement these sutras, I need the ganapatha, and some sutras require the semantic categories. First I need the sankhya vachaka shabda, like in the case of akshashalaka sankhya. So I have to get the list of sankhya vachaka shabdas, and you can see sankhya vamshena, sankhya purva dvigo. Here we need the concept called sankhya. And gunavachana, what is the concept of gunavachana? Gunavachana, gunavachaka shabda ये वर्तन्ते, gunavachana शब्दाः ये वर्तन्ते, तेषां तत्र कथं वा अस्माभिः अनुप्रयोगः कर्तव्यः. नदीवाचकाः, नदीभिश्च, नदीवाचक शब्दानां तत्र संग्रहः कर्तव्यः, व्यञ्जनवाचक शब्दानां संग्रहः कर्तव्यः. एवं एतत् सर्वमपि अपेक्षितं. पश्यन्तु, एवं लिखितम्. अनन्तरं अत्र पश्यन्तु, नो एक्स्ट्रा सिमेंटिक इन्फॉर्मेशन नीडेड फॉर इम्प्लिमेंटेशन. अत्र एक्स्ट्रा इनपुट अनपेक्षितमस्ति. नाम सिमेंटिक्स नाम आर्थिक पक्षाः ये वर्तन्ते, अर्थं मनसि निधाय अस्माभिः किमपि कार्यं कर्तव्यं चेत् तत् अस्माभिः अत्र निर्दिष्टमस्ति. किन्तु अर्थम् अनपेक्ष्य, नाम पदं दृष्ट्वा अस्माभिः किमपि कर्तव्यं चेत् तत्र सूची अस्ति वा इत्युक्ते तत्र सूची वर्तते. पञ्चमी भयेन, अनन्तरं न निर्धारणे, अर्थं नपुंसकम्, एतत् सर्वं वर्तते. तेषां तत्र सूची अस्माभिः सामान्यतया तत्र निर्दिष्टा. एवमेव अत्र समासान्त प्रत्ययाः वर्तन्ते, तेषां सूची. अत्र पुनः अर्थः अपेक्षितश्चेत् स्वाङ्गवाची इत्युक्ते स्वाङ्गवाचकानां शब्दानां सूची अपेक्षिते. यावत् पर्यन्तं मम पार्श्वे स्वाङ्गवाचकानां शब्दानां तत्र सूची नास्ति तावत् पर्यन्तम् अहम् एतेषां सूत्राणां इम्प्लिमेंटेशन कर्तुं न शक्नोमि. अवगम्यते? So if I don't have the list of these, categories, then it is very difficult for me to implement these sutras. So first I have classified the sutras based on their operations into these categories. For each and every category I have listed. So Purnipataha, Aluk Samasaha, okay, Purvapada Karya. Like that I have listed all the categories. So this is the thing. After that, sometimes, see, we have understood that if you want to apply a particular rule, there are some sort of conditions. Padasya
पद आजी आति गो upahata. So if pada word is there and it is being followed by either aji, ati or padajyati gopahateshu, ga upahata, then pada changes to pad. So here condition is there. If the word is pada and it is being followed by either of these, then you have to replace pada with pad. So this is conditional expressions. Conditional means some sort of condition is there. If you have this word, then only you have to replace. So that is called conditional expressions. Some sort of, the other one is morphological analysis of a word is needed. So if you want to apply this rule, Swayam Tena, you should know whether the other word is Kridanta or not, especially Ktanta or not. So here morphological analysis of a word is required. Swayam Krutam, right? So here the second word is Krita or not. I mean that Kta or not, you have to understand. What this rule is saying is, if a first word is Swayam, which is an Avyaya, and the second word is Ta, ending word, then you can form a compound. Purvapadam Swayam iti Avyayam edi Uttarapadena Tantena पूर्वपदम यदि स्वयं भवति अनन्तरं उत्तरपदम यदि तान्तं भवति तदा कश्चन समासः भवितुम् अर्हति इति तर्हि तान्तम् अस्ति वा न इति द्रष्टव्यं तदर्थं मह्यं मार्फोलॉजिकल एनालिसिस अपेक्षितमस्ति अनन्तरं सेमांटिक कैटेगरी सो पूर्वान्न कृत तेन अहोरात्र अवयवाः सो द सेकंड वर्ड शुड बी तान्ता and the first word should be ahoratra avayava, whether it is a part of day or night. So here I need the semantic information. So purvana, how can I know that whether it is a part of day or night? So I have to list the ahoratra avayavachakas from Amara Kosha or some other kosha. So this purvana is a avayavachi of day. Okay. So that's why I need this semantic category and pragmatic information. Pragmatic information नाम बहिष्ठात् नाम कदाचित् दास्याः पुत्रः इति कश्चन प्रयोगः वर्तते. दास्याः पुत्रः तत्र षष्ठी समासस्य अलुक् विधीयते. तस्य कः अर्थः? आक्रोशे गम्यमाने एव षष्ट्याः अलुक्. आक्रोशः कथं गम्यते इत्युक्ते सेमांटिक कैटेगरी नास्ति, बहिर्गत्वा अस्माभिः द्रष्टव्यमस्ति. दास्याः पुत्रः इति एवं किञ्चित् तत्र टोन् वा अनन्तरं तत्र कश्चन अर्थः प्रतीयते चेत् अस्माभिः अत्र अयं वर्तते इति वक्तुं शक्यते, किन्तु सामान्यतया वयं न जानीमः. सो ऐ नीड् दिस् इन्फर्मेशन् आल्सो. सो वाट् ऐ नीडेड् वास् ऐ नीड् ए लिस्ट् आफ् गणपाठास् एण्ड् लेक्सिकान् नाम शब्दकोशः. तत्र सेमांटिक इन्फर्मेशन् अपि अपेक्षितम् एवं मार्फोलॉजिकल एनालिसिस् अपि अपेक्षितम्. एतत् सर्वम् आवश्यकम् आसीत् मम इम्प्लिमेण्टेशन् समये. अनन्तरं सेमांटिक कैटेगरीस् विषये एतत् सर्वं मया लिखितम्. एतस्य विश्लेषणं मया एवं कृतमस्ति. पदार्थः तत् कुत्र अन्तर्भवति, तत् कथम् अस्माभिः अमरकोशात् अस्माभिः स्वीकर्तुं शक्यते, एतत् सर्वम् एवं तत्र लिखितमस्ति. भवन्तः मम थीसिस् मध्ये द्रष्टुं शक्नुवन्ति. अनन्तरम् उपाधिवाचकानां विषये अत्र पश्यन्तु. पाणिनीय व्याकरणोदाहरणकोशः इत्याख्यः कश्चन ग्रन्थः वर्तते, नाम किञ्चित् पुस्तकं वर्तते, पाण्डिचेरी द्वारा तत् प्रचलितं वर्तते. तत् दृष्ट्वा मया इदं कार्यं कृतं. तत्र एकैकस्यापि समासस्य तत्र उदाहरणानि दत्तानि, नाम प्रक्रिया सर्वापि दर्शिता. तत्र मया यत् कृतं तस्य च मध्ये भेदः वर्तते. एतेषां पुस्तके क्वचित् इतस्ततः वर्तते, क्रमे भेदः वर्तते, किन्तु मम तावत् तत्र सर्वदा अस्माभिः महाभाष्यम् अनन्तरं नागेशेन यदुक्तं, सिद्धान्तकौमुदीकारेण किञ्चित् उक्तं, तत्सर्वं मनसि निधाय अस्माभिः एतत् कार्यं कृतम्. एवं फ्यूचर् डैरेक्षन्स् विषये किञ्चित् वक्तव्यमस्ति. एतत् अधुना समास नाम घटकद्वयं पदद्वयम् अस्ति चेत् तत्रैव समासः अस्माभिः द्रष्टुं शक्यते.
अत्र मार्फोलॉजिकल एनालिसिस अपेक्षितमस्ति। अधुना तावत् समासस्य स्वरविषये मया किमपि कार्यं न कृतम्। अनन्तरं सुबन्त नाम महाराजः इति न दर्शयति, महाराज इति प्रातिपदिकं मात्रं दर्शयति। इदम् एतत् डेमो दर्शयामि अधुना, भवन्तः पश्यन्ति एकवारम्। पश्यन्तु, इदं किं करोति तत्र मया लिखितं। दिस कंपाउंड जनरेट्स अ संस्कृत कंपाउंड फ्रॉम एन अलौकिक विग्रह। अत्र पश्यन्तु, सिद्धांत कौमुदीतः भवन्तः चेतुं शक्नुवन्ति प्रक्रिया द्रष्टव्या चेत्। यदि भवन्तः स्वीयम् उदाहरणं दिच्छन्ति चेत् तदपि कर्तुं शक्यते। अत्र सिद्धांत कौमुदीतः पश्यन्तु। Here I have listed the examples taken from सिद्धांत कौमुदी। एवं अत्र पश्यामः, आपन्न जीविका इत्यस्ति। अत्र पश्यन्तु, तत्पुरुष समासः विधायक सूत्रं वर्तते प्राप्तापन्ने च द्वितीयया इति। अनन्तरं समासान्त प्रत्ययः नास्ति, प्रातिपदिक संज्ञा वर्तते कृत्यति समासश्च इत्यनेन सूत्रेण। अनन्तरं अस्य आपन्नसु इत्यस्य प्रथमानिर्दिष्ट इत्यनेन उपसर्जन संज्ञा पूर्णिपातः। आपन्न जीविका इति भवति वा? हेलो, भवति वा? आपन्न जीविका इति भवति। जीविका आपन्नः इत्यपि भवति खलु? रूपद्वयं भवति वा न वा? प्राप्तापन्ने द्वितीया। हेलो, श्रोतुं शक्यते? न, तत्र प्रथमनिर्दिष्टं समासोपसर्जनम् इत्यनेन प्राप्तापन्ने द्वितीयया अथवा प्राप्तापन्न शब्दे प्रथमाविभक्तौ सन्ति खलु? सत्यम्, अतएव मया पृष्टम्। एवं तत्र आपन्न जीविका इत्येव भवति। अन्ततो गत्वा आपन्न जीविका इति रूपं दर्शितं। तत्र आपन्न जीविका इत्यत्र तावत् प्रातिपदिकं मात्रं दर्शयति। एवं एतत् पश्यामः। इष्टका चितासु, इष्टकाभिश्चितासु कर्तृकरणे कृता बहुलम् इत्यनेन सूत्रेण समासः वर्तते। अत्र एतत् सर्वं यन्त्रम् ऑटोमेटिकली करोति। उपसर्जन निर्धारणं कंपाउंड कैन नॉट बी फॉर्म्ड। ओके, अत्र पश्यन्तु, कुतः एतत् सर्वं दर्शयति इत्युक्ते अत्र मॉर्फोलॉजिकल एनालिसिस नास्ति। एवं चिता इति एतत् अस्ति वा न वा इति तत्र न दर्शयति। अतः अत्र क्लेशः वर्तते। पश्यन्तु, अत्र सर्वमपि कार्यं कृतं, किन्तु क्वचित् इतस्ततः अपि भवति। एवं एक्युरेसी सम्यक् एव अस्ति, किन्तु क्वचित् अस्माभिः इतोपि द्रष्टव्यमस्ति। तद् भवन्तः अपि एकवारं पश्यन्तु। दृष्ट्वा तत्र इतोपि अस्माभिः एन्हान्स् कथं वा कर्तुं शक्यते इति भवन्तः यदि लिखित्वा यच्छन्ति चेत् इतोपि अस्य इम्प्रूव्मेण्ट् भवितुमर्हति। टेस्टिङ्ग् अपेक्षितमस्ति। एवमेव इन्द्रासु अग्निषु इति वर्तते। हाँ, चार्थे द्वन्द्वः इत्यनेन सूत्रेण समासः वर्तते। अत्र पश्यन्तु, पूर्णनिपातः द्वन्द्वेगी इत्यनेन विहितः, अग्नि अनन्तरम् इन्द्रासु इति। किम् अयं समासः युज्यते अग्नीन्द्रः इति? अग्नीन्द्र यदि अस्ति कृते अग्नीन्द्रः न अग्नीन्द्र इति उच्यते। अग्नीन्द्र इति किं भो तद् समासः युज्यते वा? इन्द्राग्नि इति खलु भवेत्। इन्द्राग्नि इति खलु भवेत्। उभय अग्नीन्द्र इति न भवेत् वा?
तत्र द्वन्द्वे घी इति द्वन्द्वसमासे घिसंज्ञकं पदं यद् वर्तते तत् आदौ प्राक् प्रयोक्तव्यम् इति उच्यते, किन्तु अजाद्यदन्तम् इति वर्तते। अजादिः अदन्तः यः शब्दः वर्तते तस्य प्राक् प्रयोगः कर्तव्यः इति वर्तते। तर्हि किम् उभयोऽपि साधु वा उत असाधु वा तद् भवन्तः निश्चिनुवन्तु। एवं तद् मया एवम् उच्यते। उभयथापि अग्नीन्द्र इत्येव भवेत्। उभयता न भवति। यदि भवन्तः अजाद्यदन्तम् इति सूत्रं तत्र स्वीकुर्वन्ति चेत् तर्हि अग्नीन्द्रः इति न भवति, इन्द्राग्नि इति भवति। एवं अजाद्यदन्तम् इति सूत्रेणापि आकारे एव खलु अग्निशब्दस्य भवति। अतः उभयथापि अकारस्य वा नास्ति अजाद्यन्तम् अजादि अदन्तम् अजादि शब्दः भवेत्, अजादिः भवेत् एवं अदन्तश्च भवेत्। इन्द्र इति अजादिः एवं अदन्तः, अतः इन्द्र शब्दस्य कदाचित् प्राक् प्रयोगः भवितुम् अर्हति खलु इति मम प्रश्नः। एवं तथापि तर्हि कथं भवेत्? तर्हि कथं भवेत् इत्युक्ते तर्हि अन्ततो गत्वा अग्नीन्द्र इति वा भवति इन्द्राग्नि इति वा भवति इति। उभयं नाम वस्तुतस्तु इन्द्राग्नि इत्येव भवति इति मम अभिप्रायः। अजाद्यदन्त इति उक्तत्वात् अत्र अदन्त इत्यत्र तपरसत्कारस्य सूत्रस्य प्रवृत्तिः सम्भवति किम्? सत्यं भवति। तर्हि तथैव भवति, इन्द्राग्नि इत्येव भवति। अत्र किञ्चित् विलम्बेन आगच्छति एतत् सर्वं भवन्तः द्रष्टुं शक्नुवन्ति। एतत् सर्वमपि अधुना न दर्शयामि, यतोहि महान् समयः तत्र सर्वर् मध्ये किञ्चित् प्राब्लम् अस्ति इति भावयामि। अत्र मम इण्टर्नेट् कनेक्षन् मध्ये तद् भवन्तः एकवारं पश्यन्तु। हलो, भवन्तः एकवारम् उद्घाट्य द्रष्टुं शक्नुवन्ति। अयम् एकः प्रकारः वर्तते, सिद्धान्तकौमुदीतः द्रष्टुं शक्नुवन्ति। एवमेव मै ओन् एक्साम्पल् इति वर्तते खलु, तदपि दर्शयामि। यन्त्रं किञ्चित् स्लो प्रचलति इति भावयामि अहम्। एकं निमेषम्। अत्र पश्यन्तु, राजन्नस् पुरुषसु इति मया दत्तं। समासप्रकारः तत्पुरुषः षष्ठी इति। अनन्तरं अत्र समासान्तप्रत्ययः कोऽपि नास्ति, कृत्यत् समासाश्चित्यनेन समाससंज्ञा प्रातिपदिकसंज्ञा विहिता। अनन्तरं राजन्नस् पुरुषसु प्रथमनिर्दिष्ट समासोपसेचने एतत् सर्वं वर्तते। अधुना प्रश्नः अत्र पश्यतु, किम् अनेन समासेन आक्रोशार्थः गम्यते वा? यतोहि तत्र षष्ट्या आक्रोशे इति सूत्रं वर्तते खलु अलुक् समासे, तदत्र षष्ट्या इत्युक्ते षष्ट्यन्तेन आक्रोशार्थः गम्यते वा न वा इति, अतः एतत् पृच्छति। अधुना मया उच्यते नो, तर्हि सुब्लुक् वर्तते। तर्हि मध्ये पदकार्यमपि वर्तते, अन्ततो गत्वा राजपुरुष इति समस्तपदं द्रष्टुं शक्नुवन्ति। यदि अत्र मया उच्यते यस् इति, तर्हि अत्र कश्चन क्लेशः वर्तते, अग्रे न गच्छति। भवतु, वस्तुतः राज्ञः पुरुष इति दर्शयति, किन्तु यन्त्रं स्लो वर्तते मम यन्त्रम्। एतत् सर्वं किञ्चित् द्रष्टव्यमस्ति। एवमेव भवन्तः यत्किमपि स्वीयम् उदाहरणं दातुम् अत्र शक्नुवन्ति। विधायकसूत्रं नाम एतत् केषाम् उपयोगाय भवति इत्युक्ते, ये शास्त्रम् अधीतवन्तः तत्र क्वचित् संशयः भवति चेत्, प्रक्रिया पाठनीया चेत् अन्येभ्यः तदा अस्य उपयोगः भवन्तः कर्तुं शक्ष्यन्ते। अनन्तरं विधायकसूत्रम् अवश्यं ज्ञातव्यमस्ति। नाम पश्यन्तु, इयं तावत् विधायकसूत्रसूची वर्तते। अत्र सन्ति बहूनि विधायकसूत्राणि, एतेषां सूची वर्तते। अतः भवतां तत्र अस्मिन् विषये अवश्यं ज्ञानं भवेत्, तदा भवन्तः सम्यक् पाठितुं शक्ष्यन्ते।
इतः प्राक् यद् दर्शितं सिद्धान्तकौमुदीतः तत् भवतां संशयः वर्तन्ते चेत् भवन्तः उद्घाट्य द्रष्टुं शक्नुवन्ति। अत्र रेडिमेड एग्जाम्पल्स् अस्माभिः दत्तं वर्तते एतत् सर्वं, तद् भवन्तः उद्घाट्य द्रष्टुं शक्नुवन्ति। एवम् अत्र संशयः वर्तन्ते वा? अस्मिन् विषये संशयाः सन्ति चेत् पृच्छन्तु। नास्ति आचार्यः। नास्ति आचार्य। पूर्वनिपातनियमानाम् अनित्यत्वं तादृशमपि अस्ति खलु? तस्मिन् सन्दर्भे किं क्रियते? पूर्णिपातनियमानाम् अनित्यत्वं कथं वर्तते? एकम् उदाहरणं अस्ति खलु, स्मर्यते सम्यक् नास्ति। पूर्णिपातनियमानाम् अनित्यत्वं नास्ति, समासान्तविधेः अनित्यत्वम् इति वर्तते। एवं कुत्रापि अनित्यत्वं समासान्तविधिरनित्यः इति काचित् परिभाषा वर्तते। यदि अहं सम्यक् स्मरामि चेत् तत्र ज्ञापकमपि इदम् उक्तं, प्रत्ययरंश्वादेशस्तत्पुरुषे वा किमपि अस्ति, तत् सम्यक् न स्मरामि अहं। द्वन्द्वविषये अहं पृच्छामि। द्वन्द्वविषये किमपि अस्ति खलु, न स्मर्यते सम्यक्, किन्तु द्वन्द्वविषये अनित्यत्वम् अजाद्यबन्धम् इत्यादीनाम् अनित्यत्वं तादृशमपि अस्ति खलु, न स्मर्यते। तदेव यदि स्मरणे आगच्छति चेत् श्वः विचारयामः। एवम् अनन्तरम् इतोपि एकं दर्शनीयमस्ति मया, न्यायचित्रदीपिका इति एकं वर्तते, तद् दर्शनीयमस्ति मया अद्य। अत्र पश्यन्तु, अत्रापि एवमेव वर्तते। नव्यन्याय एक्स्प्रेशन्स् भवन्ति खलु, छात्राणां कथम् अस्माभिः बोधयितुं शक्यते इति विषये मम मित्रं वर्तते अर्जुन इति, सः अधुना मणिपाल विश्वविद्यालये सहायक आचार्यपदे वर्तते, नैयायिकः। सः इदं कार्यं कृतवान्, शोधकार्यं। तत्र आदौ अत्रापि पदच्छेदः भवति, अनन्तरम् अन्वयनिर्धारणं भवति। इतः प्राक् यदा अस्माभिः दृष्टं काम्पौण्ड् प्रोसेसर् विषये तत्सर्वम् अत्रापि भवति। अनन्तरं समासनिर्धारणं कथं वा कर्तुं शक्यते एतत् सर्वमपि तत्र लिखितमस्ति। दर्शनेऽस्मिन् तावदेव अत्र सेलेक्टेड एग्जाम्पल्स् फ्रॉम नव्यन्याय टेक्स्ट् इति एकं वर्तते, अनन्तरं मै ओन् एग्जाम्पल् इति वर्तते। अधुना नव्यन्याय टेक्स्ट् पश्यामः। अत्र पश्यन्तु, उदाहरणानि वर्तन्ते। गन्धनिष्ठ आधेयता निरूपिता अधिकरणता इति वर्तते आदौ, तत् पश्यामः सेग्मेण्टर् कथं करोति इति। पश्यन्तु, गन्धनिष्ठ आधेयत निरूपित अधिकरणता इत्यस्य विश्लेषणं नाम पदच्छेदे एवं वर्तते, गन्धनिष्ठ आधेयत निरूपित अधिकरणता इति। अनन्तरं पार्स् कुर्मः विश्लेषणं। तर्हि अत्र पश्यन्तु, गन्धनिष्ठ आधेयता निरूपित अधिकरणता इति अस्य पश्यन्तु कान्स्टिट्युएन्सी पार्स् ह्यः अस्माभिः दृष्टं खलु। गन्धनिष्ठ इति एकं पदं वर्तते, समासः। अनन्तरं गन्धनिष्ठा या आधेयत, गन्धनिष्ठ आधेयत, गन्धनिष्ठ आधेयतया निरूपितः, गन्धनिष्ठ आधेयत निरूपित, निरूपिता या अधिकरणता, गन्धनिष्ठ आधेयत निरूपिता या अधिकरणता, गन्धनिष्ठ आधेयत निरूपित अधिकरणता इति। तत्र कान्सेप्चुअल् ग्राफ् पश्यामः। अत्र पश्यन्तु, एवं गन्धनिष्ठ आधेयत निष्ठत्वसम्बन्धः वर्तते, एवं गन्धानन्तरं आधेयत मध्ये, अनन्तरं आधेयता अधिकरणता मध्ये तावत् निरूपितसम्बन्धः वर्तते, निरूपितत्वम् इति कश्चन सम्बन्धः वर्तते खलु। गन्धनिष्ठ आधेयता निरूपित अधिकरणता इति एतत् कान्सेप्चुअल् ग्राफ् इति उच्यते। एतत् अस्माभिः दृष्ट्वा नाम झटिति बोधः भवितुमर्हति, कुत्र किं पदं कुत्र केन सम्बन्धेन अन्वयति इति एतत् सर्वं दृष्ट्वा अस्माभिः झटिति अवगन्तुं शक्यते इति। एवम् अनन्तरम् अत्र पश्यन्तु, कंपाउंड टाइप आइडेंटिफायर इति। अत्र पश्यन्तु, गन्धनिष्ठ इति पदद्वयम् अस्माभिः आदौ योज्यते, एतत् मिलित्वा किं भवति गन्धनिष्ठ इति। गन्धनिष्ठ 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 आधेयत, गन्धनिष्ठ आधेयत, गन्धनिष्ठ आधेयत निरूपित, गन्धनिष्ठ आधेयत निरूपित, गन्धनिष्ठ आधेयत निरूपित या अधिकरणता, गन्धनिष्ठ आधेयत निरूपित अधिकरणता। गन्धे निष्ठ गन्धनिष्ठ T7 सप्तमी तत्पुरुष समासः। गन्धनिष्ठ आधेयत, गन्धनिष्ठ आधेयत इति कर्मधारय समासः। गन्धनिष्ठ आधेयतया निरूपितः, गन्धनिष्ठ आधेयत निरूपित इति
तृतीय तत्पुरुष समासः पुनः गन्धनिष्ठ आधेयत निरूपिता या अधिकरणत गन्धनिष्ठ आधेयत निरूपिता अधिकरणत इति कर्मधारय समासः एवं एवं ज्ञातुं शक्यते एतत् बोधयितुं वयं शक्नुमः छात्राणां नाम नवीन्यायपाठ नाम न्यायपाठः यदा अस्माभिः पाठ्यते तदा एतत् सर्वम् अस्माभिः उपयोक्तुं शक्यते अत्र ओन् एक्साम्पल् तावत् अहम् अधुना दातुं नेच्छामि दातुं शक्यते न शक्यते इति नास्ति हेतु समानाधिकरण अत्यन्ताभाव प्रतियोगी साध्य समानाधिकरण्यम् एतत् कारणतायाः लक्षणमिति मन्ये एवं नैयायिकः यः कोऽपि अस्ति वा अत्र बहवः सन्ति एवं खलु हाँ कारणता लक्षणं खलु कारणं नाम किं भवति इत्युक्ते तत्र तद्विषये उच्यते खलु हेतु समानाधिकरण नाम समानाधिकरणम् इत्युक्ते हेत्वाधिकरण अत्यन्ताभाव प्रतियोगी साध्य समानाधिकरणम् इति उच्यते तद्विषये एवम् उच्यते अत्र नागच्छति किमपि किं जातमिति अत्र सेलेक्ट् कर्तव्यमस्ति सम्बन्धाः अस्माभिः चेतव्याः समानाधिकरण अत्यन्ताभाव अप्रतियोगी साध्य अधुना पश्यामः वि कान्सेप्चुअल रिलेशन आर् इत्युक्ते रिलेशन एवं तत्र सम्बन्धः वर्तते इति अनेन किञ्चित् इतोपि एतत् सर्वं हेतु समानाधिकरणस्य कः सम्बन्धः वर्तते इति एतत् सर्वं तत्र न दर्शितमस्ति तदेव एकवारं मयापि किञ्चित् अत्र द्रष्टव्यमस्ति यतोहि कथं मया किञ्चित् अन्यथा कृतं वा इति नाम अन्ततो गत्वा एतत् सर्वं किमर्थं दर्शयन् अस्मि इत्युक्ते तत्र शास्त्रस्य नाम न्यायशास्त्रं वा भवतु व्याकरणशास्त्रं वा भवतु मीमांसा वा भवतु उत साहित्यशास्त्रं वा भवतु नाम विशिष्य अलङ्कारशास्त्रं वा भवतु तेषाम् उपयोगः यन्त्रमाध्यमेन कथम् अस्माभिः कर्तुं शक्यते इति विचिकित्सा भवति तत् कथं कृतमिति अन्यः विषयः किन्तु यन्त्रमाध्यमेनापि कर्तुं शक्यते इति अस्माभिः ज्ञायते तस्य उदाहरणानि इमानि भवितुम् अर्हन्ति नाम तत्र मध्ये लाजिक् भवति तत्र प्रोग्रामिङ्ग् तत् सर्वं भवति तत् अन्यः विषयः किन्तु कथम् अस्माभिः एतत् सर्वं कर्तुं शक्यते इत्यत्र वस्तुतः शक्यते वा इति आदौ प्रश्नः भवति स्म पश्यतु संस्कृतं पश्यन्तु संस्कृतम् इति एकं वर्तते एकं संस्कृते इति एका भाषा वर्तते तत्र शास्त्राणि वर्तन्ते किन्तु शास्त्राणाम् अनुप्रयोगः यन्त्रमाध्यमेन कर्तुं शक्यते वा इति विचिकित्सा तु अवश्यं भवत्येव तत्र उपायाः के कथम् अस्माभिः कर्तुं शक्यते तत्र नियमाः के वर्तन्ते एवं मम मनसि काचित् भावना अधुना उत्पन्ना तर्हि झटिति मया यन्त्रस्य पुरतः उपविश्य झटिति इतस्ततः किञ्चित् प्रोग्राम् लिखित्वा कर्तुं शक्यते चेत् तथा नास्ति कश्चन क्रमः भवति एवं यत्किमपि अहं करोमि चेत् तथा नाङ्गीकुर्वन्ति तत्र कश्चन क्रमः भवति तं क्रमं मनसि निधाय अस्माभिः एतत् सर्वं कर्तव्यमस्ति तत्र NLP मध्ये वा भवतु काम्पिटेशन् लिङ्ग्विस्टिक्स् मध्ये वा भवतु सः क्रमः अस्माभिः अवश्यं ज्ञातव्यः नाम यन्त्रमाध्यमेन अस्माभिः कर्तुं शक्यते तदर्थम् अस्माकं कृते ट्रैनिङ्ग् अपेक्षितं किञ्चित् प्रोग्रामिङ्ग् लाङ्ग्वेज् विषये किञ्चित् ज्ञातव्यमस्ति प्रोग्राम् नाम यन्त्राय कथम् अस्माभिः बोधनीयमस्ति तत् यदि भवन्तः जानन्ति चेत् एतत् सर्वमपि कर्तुं शक्नुवन्ति तत्र क्लेशः नास्ति वस्तुतस्तु अत्र गुरुकुलछात्राः वर्तन्ते केचन हैदराबाद् विश्वविद्यालये तेषां तत्र प्रोग्रामिङ्ग् विषये आदौ ज्ञानं नासीत् किन्तु अत्र आगत्य नाम तत्र गत्वा शोधप्रबन्धकार्ये यदा निमग्नाः आसन् तदा ते एतत् सर्वम् अभ्यस्तवन्तः अनन्तरं ते स्वयमेव प्रोग्राम्स् लिखित्वा एतत् सर्वमपि कृतवन्तः अयम् अर्जुनः गुरुकुलछात्रः अहमपि गुरुकुलछात्रः अनन्तरम् एवमेव बहवः एवं कृतवन्तः तत्र अस्माकं पूर्वपरिचयः वर्तन्ते तेपि अत्र आगत्य कार्यं कर्तुं शक्ष्यन्ति तत्र
निर्बन्धः नास्ति येषां तत्र सङ्गणकज्ञानं भवति ते एव कर्तुं शक्नुवन्ति, संस्कृतज्ञाः कर्तुं न शक्नुवन्ति इति मिस्कन्सेप्शन् वर्तते। संस्कृतज्ञाः अपि कर्तुं शक्ष्यन्ति, तेषां किञ्चित् ज्ञानम् अस्माभिः दीयते, यावदपेक्षितं तत्सर्वं दीयते, तद् आधारीकृत्य ते एतत् सर्वं नाम यानि कार्याणि अस्माभिः कर्तुं शक्यानि तानि वयं कर्तुं शक्ष्यामः इति एवं वर्तते। अतः मया अद्य चिन्तितं समासव्युत्पादकयन्त्रम् अनन्तरं न्यायचित्रदीपिकायाः विषये किञ्चित् वक्तव्यम् इति। अतः एतत् सर्वम् अस्माभिः अद्य दृष्टम्। एतस्मिन् विषये भवन्तः तत्र संस्कृत अत्र आगत्य भवन्तः अत्र थीसिस् वर्तते, थीसिस् मध्ये भवन्तः द्रष्टुं शक्नुवन्ति एतावत् पर्यन्तम् अस्मिन् क्षेत्रे ये कार्यं कृतवन्तः तेषां शोधप्रबन्धाः अत्र वर्तन्ते, भवन्तः द्रष्टुं शक्नुवन्ति। एम्फिल् थीसिस् अपि एम्फिल् डिसर्टेशन् अपि अत्र वर्तते, भवन्तः द्रष्टुं शक्नुवन्ति। अनन्तरं विविधानि साधनानि वर्तन्ते, मार्फोलॉजिकल एनालाइजर, संधिः, अनन्तरं ट्रांसलिटरेशन, एतत् सर्वं भवन्तः उपयोक्तुं शक्ष्यन्ति। एकवारं पुनः शुक्रवासरे कक्षा भवति खलु, तत्र एकवारम् अहं पाठयामि एतत् सर्वमपि किञ्चित् कथम् एतेषाम् उपयोगः कर्तुं शक्यते इति। तेन भवन्तः झटिति उपयोक्तुं शक्ष्यन्ति। एवम् अद्यतनपाठे केऽपि संशयाः वर्तन्ते चेत् मां पृच्छन्तु अधुना। अहं श्वः वा शुक्रवासरे वा कक्षा कदा भवति? श्वः नास्ति खलु, श्वः गुरुवासरः खलु, शुक्रवासरे वर्तते। शुक्रवासरे किं क्लेशः अस्ति? दशमं दिनं क्लेशः अस्ति वा भवतां? नास्ति नास्ति। एवं शुक्रवासरे यथावत्, शुक्रवासरे इत्युक्ते परश्वः 28 खलु, भवतां तत्र कक्षाः भवन्ति चेत् भवतु, नास्ति चेत् प्रातःकाले अपि कर्तुं शक्यते। यदि भवतां तत्र अन्यानि कार्याणि भवन्ति इति भवन्तः चिन्तयन्ति चेत् प्रातःकाले अपि कदाचित् भवितुम् अर्हति। यदि प्रातः सर्वे आगच्छन्ति इति वदन्ति चेत् अहं प्रातः अपि पाठयितुं शक्नोमि। तद् भवन्तः विचिन्त्य मां सूचयन्ति चेत्, आचार्याः उदयकुमार महोदयः सूचयन्ति चेत् तदनुगुणं वयं करिष्यामः। सर्वान् एकवारं पृष्ट्वा अहं वदामि। आम्, एकवारम् अहं पृष्ट्वा वदामि। एवम् आचार्य, शुक्रवासरे कदाचित् तद् समयस्य निर्धारणं यदि भवति चेत् तदा अस्तु। तर्हि अन्येषु शास्त्रेषु तत्र न्यायशास्त्रे दर्शितं PhD थीसिस्, तत्र टूल्स् सर्वं, व्याकरणशास्त्रे अपि दर्शितम्। अन्येषु शास्त्रेषु वेदान्तशास्त्रे, अलङ्कारशास्त्रे, तत् एतावत् पर्यन्तं शास्त्रे मीमांसाशास्त्रविषये अधुना तत्र ये ये विषयाः वर्तन्ते तेषां विषयाणां तावत् सङ्ग्रहः अस्माभिः क्रियमाणः वर्तते। ईदृशं टूल्स्, ईदृशानि टूल्स् नास्ति, टूल्स् न सन्ति आचार्य, किन्तु तत्र ये ये विषयाः निर्दिष्टाः, तत्र अन्वयः कथं कर्तव्यः, अनन्तरं कथम् एतत् सर्वं कर्तव्यम् इति तत्र मीमांसायां तत्र उच्यते खलु, तत् सर्वम् अस्माभिः अत्र उपयुक्तं। ते विषयाः तत्र योजिताः। व्याकरणे अनन्तरं न्याये च अधुना तत्र टूल्स् लभ्यन्ते। साहित्येपि किञ्चित् कार्यं कर्तव्यम् इति अधुना तेषां मनीषा वर्तते, तदर्थं कश्चन समयः अपेक्षते एव। अतः ये तावत् उत्सुकाः वर्तन्ते ते तत्र मेल् लेखितुं शक्ष्यन्ति मम महाभागाय, तत्र कार्यं कथं कर्तव्यम् एतत् सर्वं तत्र अस्माभिः नाम ताभिः उच्यते। सिस्टम् लैंग्वेज अत्र C++, जावा इत्यादि विषयेषु अपि ट्रैनिंग दीयते वा? ट्रैनिंग तत्र तथा न दीयते। यदपेक्षितं NLP कृते यदपेक्षितं तदेव पाठ्यते। तत्र पाठ्यते वा? नाम शोधकार्ये अङ्गत्वेन पाठ्यते, किन्तु विशिष्य तावत् विशिष्य न पाठ्यते। शोधकार्यार्थं तत्र योजना करणीया, योजनीयम्, एवमेवं, अन्यथा न दीयते।
अन्यथा इत्युक्ते तदेव भवतां तत्र संस्कृतशास्त्रज्ञानम् अस्ति चेत् भवतां कृते अन्यत् दीयते टापिक् नाम तैः साकं कार्यं नाम यदि भवन्तः चिकीर्षन्ति चेत् तर्हि भवतां कृते तत् कार्यं दीयते यदि येषां सङ्गणकज्ञानं वर्तते शास्त्रज्ञानं नास्ति तेषाम् अन्यत् कर्म दीयते एवं तत्र एकेन एतत् सर्वं कर्तुं न शक्यते खलु सङ्गणकज्ञाः अपि भवेयुः शास्त्रज्ञाः अपि भवेयुः उभयोः मेलनं यत्र भवति तदेव एतत् सर्वं सम्यक् भवितुमर्हति एवं खलु अतः एतत् सर्वमपि अस्माभिः कर्तुं शक्यते नास्ति इति न शब्दः आचार्याः शब्दः तदेव अत्र सङ्गणकज्ञाः अनन्तरं शास्त्रज्ञाः द्वयोः तत्र सहकारः परस्परसहकारः परस्परं भावयन्तः इति वर्तते खलु तद्वत् अपेक्षितमेव एतत् सर्वमपि नास्ति चेत् तत् कार्यं कर्तुं एकेन द्वयमपि न पठ्यते नास्ति तथा नास्ति पठितुं शक्यते क्लेशः नास्ति तत्र अस्माभिः तावत् तदेव पठितम् अङ्गत्वेन किन्तु शोधकार्ये एतत् सर्वं भवितुम् अर्हति किन्तु सामान्यजनाः ये कार्यं कर्तुम् इच्छन्ति तर्हि तेषां तत्र अवश्यं शोधकार्ये पञ्जीकरणं कर्तव्यम् इति तथा नास्ति खलु निर्बन्धः किन्तु भवतां तत्र रुचिः वर्तते NLP विषये नाम काम्पिटेशनल् लिङ्ग्विस्टिक्स् मध्ये किञ्चित् कार्यं कर्तव्यमस्ति इति अतः भवतां यत्र इच्छा वर्तते तत्सम्बद्धं कार्यं दीयते यदि भवन्तः शास्त्रज्ञाः तर्हि शास्त्रसम्बद्धं किञ्चित् कार्यं दीयते अन्यः कश्चन सङ्गणकज्ञः वर्तते तस्य तावत् सङ्गणकविषयकं किञ्चित् कार्यं दीयते एवं तर्हि संशयः अस्ति वा अपेक्षते तद् दीयते इति एवं गणकेन्द्रस्य भाषा का आचार्य नाम एतादृश प्रोग्रामिङ्ग् कर्तुं नास्ति नास्ति तत्र प्रोग्रामिङ्ग् लाङ्ग्वेजेस् बह्व्यः वर्तन्ते सिण्टाक्स् भिद्यते एकैकस्यापि एकैकस्याः भाषायाः सिण्टाक्स् तावत् भिद्यते वाक्यरचनाक्रमः भवति खलु एतत् सर्वं भिद्यते किन्तु कंप्यूटर् लैंग्वेज इत्युक्ते मशीन् लैंग्वेज 01 इत्येव भवन्तः यत्किमपि या कापि वा भाषा भवतु तत् अन्ततो गत्वा 01 मध्ये कन्वर्ट् करोति तदेव अवगच्छति एवं अन्ये संशयाः सन्ति वा विरमामः नास्ति चेत् अस्तु तर्हि पुनः तदेव आचार्याः सूचयन्ति तदनुगुणं शुक्रवासरे कदा भवति इति वयं पश्यामः नमस्कारः सर्वेभ्यः अस्तु धन्यवादः अद्यतनवर्गः अत्र समाप्यते श्वः वा परश्वः वा वर्गः आवश्यकः इति कृपया अत्र ग्रूप् मध्ये युष्माकम् अभिप्रायं सूचयन्तु कृपया शुक्रवासरे वा श्वः वा शुक्रवासरे अस्माकं कार्यशाला समाप्यते अन्तिमः वर्गः तद्दिने भविष्यति तर्हि शुक्रवासरे मिलामः शुभरात्रिः धन्यवादः धन्यवादः